गोपिका जीवनस्मरणं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं पञ्चमस्कन्धः अथ सप्तमोऽध्यायः। श्रीशुक उवाच भरतस्तु महाभागवतो यदा भगवतावनितल परिपालनाय सञ्चिन्तितः तदनुशासनपरः पञ्चजनिं विश्वरूपदुहितरं उपयेमे तस्यामुहवात्मजान् कार्त्स्न्येनानुरूपान्नात्मनः पञ्चजनयामास भूताधिरिव भूतसूक्ष्मानि सुमतिं राष्ट्रभृतं सुदर्शनम् आवरणं धूम्रकेतुं इति अजनापं नामैतद्वर्षं भारतम् इति यत आरभ्य व्यपदिशन्ति स बहुविन्महीपतिः पितृपितामहवधूरुवत्सलतया स्वे स्वे कर्मणि वर्तमानाः प्रजाः स्वधर्मम् अनुवर्तमानः पर्यपालयते ईजे च भगवन्तं यज्ञक्रतुरूपं क्रतुभिर्उच्चावचैः श्रद्धया हृताग्निहोत्र दर्श पूर्णमास चातुर्मास्य पशुसोमानां प्रकृतिविकृतिभिः अनुसवनं चातुर्होत्रविधिना सम्प्रचरत्सु नानायागेषु विरचिताङ्गक्रियेष्वपूर्वं यत्तत्क्रियाफलं धर्माख्यं परे ब्रह्मणि यज्ञपुरुषे सर्वदेवता लिङ्गानां मन्त्राणाम् अर्थनियामकतया साक्षात्कर्तरि परदेवतायां भगवति वासुदेव एव भावयमानः आत्मनैपुण्यमृदितकषायो हविष्वद्भर्युभिः गृह्यमानेषु स यजमानो यज्ञबाजो देवांस्तान् पुरुषावयवेष्वभ्यध्यायते एवं कर्म विशुद्ध्या विशुद्धसत्त्वस्यान्तर्हृदयाकाशशरीरे ब्रह्मणि भगवति वासुदेवे महापुरुषरूपोपलक्षणे श्रीवत्स कौस्तुभवनमालारिधर गदादिभिः उपलक्षिते निजपुरुषहृल्लिखितेन आत्मनि पुरुषरूपेण विरोचमान उच्चैस्तरां भक्तिः अनुदिनं येदमानरया जायत एवं वर्षायुतसहस्रपर्यन्तावसित कर्मनिर्वाणावसरो आदिभुज्यमानं स्वतनयेभ्यो रिक्तं पितृपैतामहं यतादायं विभज्य स्वयं सकलसम्पन्निकेतात् स्वनिकेतात् पुलहाश्रमं प्रव्राज यत्र वाव भगवान् हरिः अद्यापि तत्रत्यानां निजजनानां वात्सल्येन सन्निधाभ्यथ इच्छारूपेण यत्राश्रमपदान्युभयतो नाभिभिः दृशच्चक्रैः चक्रनदीनाम सरित्प्रवरा सर्वतः पवित्रीकरोति तस्मिन् वाव किल स एकलः पुलहाश्रमोपवने विविधकुसुमकिसलय तुलसिकाम्बुभिः कन्धमूलफलोपहारैश्च समीहमानो भगवत आराधनं विविक्त उपरत विषयाभिलाष उपभृंतोपशमः परां निवृत्तिमवाप।
अयोत्तमविरतपुरुषपरिचर्यया भगवति प्रवर्धमान अनुराग भरतृतहृदयशैथिल्यः प्रहर्षवेगेनात्मन्युद्विद्यमान रोमपुलककुलकः औत्कण्ठ्यप्रवृत्तप्रणयबाष्प निरुद्धावलोकनयनः एवं निजरमणारुण चरणारविन्दानुध्यान परिचितभक्तियोगेन परिप्लुतपरमाह्लाद गम्भीरहृदय हृधावगाढदिशनः तामपि क्रियमाणां भगवत्सपर्यां न सस्मार इत्थं धृतभगवद्व्रत ऐनेयाजिनवाससानुसवनाभिषेकार्द्र कपिशकुटिलजटाकलापेन च विरोचमानः सूर्यर्चा भगवन्तं हिरण्मयं पुरुषम् उज्जिहान्ये सूर्यमण्डलेभ्युपतिष्ठन् एतद्होवाच परो रजस वितुर्जातवेदो देवस्य भर्गो मनसेदं जजान सुरेतसादग पुनराविश्य चष्टे हंसं गृध्राणं नृषदृङ्गिरां इमः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे भरतचरिते भगवत्परिचर्यायां सप्तमोऽध्यायः। गोपिका जीवनस्मरणं गोविन्द